हरि ओम श्री गुरुभ्यो नमः। ओम स्वस्ति न इन्द्रो वृद्धद्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नो स्वस्ति नं बृहस्पतिर्दधातु। हरि ओम विश्वकर्मा धर्मकर्माणि शुभानि भवतु। हरि ओम भूर्भुवः जलसंस्कारं पर्यायवीक्षणं प्रोक्षणं दारुणं धनधनग्रामः मुद्राय पुरीं ओं गङ्गाय धृतो नमः मावयमुद्राय वत्सः जलबिम्बाय महेन्द्ररूपाय प्रचोदयाय जलबिम्बाय महेन्द्ररूपाय धीमहि तन्नो जलं प्रचोदयाय जलबिम्बाय महेन्द्ररूपाय धीमहि तन्नो जलं प्रचोदयात्। हरि ओम भूर्भुवः यजपञ्चामृतशोधनं वीक्षणं प्रोक्षणं तारणं धनधनुद्रामृतमहामुद्राय पुरीं ओं ॐ वयोः प्रतिगम्मा वयोधि वयोधा प्रतिजातन्तमयं विष्णोरराटमधिष्णापुत्रसा वैष्णवपशि विश्वता तदिक्रावणकारिसनसुराभीनमुखाकृतप्रणयागमसितारिसत तेजोधीतुक्रमसिमृतमधिदामनमाधितं वा मधोबाधा आर्लाग्यते मधुकिरन्ति सिन्धवमाघेन सन्तोषधीः त्वमङ्गवृषभोदिष्यते विश्वस्य वृक्षस्य भुवनानि पश्यन्ना। ॐ भूर्भुवस्वतस्य पितृवर्णं भर्गदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्वखण्डदीपस्थापना। ॐ अग्निमीले पुरोहितं यज्ञस्य देवमृत्युजं भोगारं रत्नधातमं अखण्डदीपाग्ने नमः। अखण्डदीपाग्ने मावयम् अखण्डदीपाग्ने अत्राय निध्याननिरोधनहृदय नमः शिरस्वासिकाय वज्रनेत्राय वज्रस्त्राय वडकुण्ठना जनं द्रामृत्य पुरीं गृह्णामि। ॐ ओम अखण्डदीपाग्ने नमः गन्धोर नमः अखण्डदीपाग्ने पुष्पाणि भूषणाः अखण्डदीपाग्ने नमः यशो अखण्डदीपाग्ने दिवमक्षाः दीपान्तप्रत्याचमन्यमस्वदाः नैविद्य संस्कारं नैवेद्यं प्रोक्षणं दारणं धनं द्रामृत्य महामुद्राय पुरीं ओम हस्ते पुस्तकं गृहीत्वा ॐ अखण्डदीपाग्ने नमः ॐ भोदीप नमस्तुभ्यं सर्वसाक्षि हविर्हवि। ॐ नमः खण्डदीपाग्ने नमः एष पुष्पाणि प्रार्थनापूर्वकं नमस्करोमि। हरि ओम भूमौ त्रिकोण षट्कोण तथा प्रजातं कुटपिटिक्षः पद्ममुद्रा अहं प्रदर्शयेत्। ॐ श्रीगुरुभ्यो नमः परमगुरुभ्यो नमः परापरगुरुभ्यो नमः परमेष्ठिगुरुभ्यो नमः आधाशक्ताय नमः अनन्ताय नमः कुर्माय नमः धर्माय नमः ज्ञानाय नमः वैराग्याय नमः ऐश्वर्याय नमः ब्रह्मणे नमः विद्यमुद्गाय नमः। ॐ अस्य श्रेष्ठादशक्षरोपालमन्त्रस्य नारदऋषिः गायत्री छन्दोऽधिष्ठात्री दुर्गा देवी देवता क्लीं बीजं सा शक्तिजगन्नाथवती गुरुसुधामुक्तिपुरुषनियोगः। त्वं क्लीं दुष्टाभ्यनो कृष्णातरुणिवासगुप्जनवल्लभाय स्वायतनामिकाय ब्रह्मनिष्ठाय हृदय नमः श्रेष्ठाधिकाय वज्रनेत्राय वज्रस्त्राय नमः। ॐ नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यन्द्रनाथाय ते नमः। ध्यानपुष्पं समर्पयामि मालायमुद्राय यतिष्ठत्रिष्ठनावाहनसंस्थापनसन्निध्याननिरोधना हृदय नमः श्रेष्ठाधिकाय वज्रगौजनेत्राय वज्रस्त्राय वज्रमुद्राय मुद्राय परिगृह्णामि। ॐ ॐ माधवाय नमः निरुजाय नमः क्लीं कृष्णाय नमः दामोदराय नमः माधवाय नमः निरुजाय नमो नमः। शङ्ख चक्र गदा पद्म सारङ्ग मुसळ वेणु खड्गपा शङ्कुश भयवर्धा धेनु मुद्राः दर्शयते। ॐ नमो क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा स्वस्तिरो भवः। ॐ मनोज्योतिदर्शतमाजस्य बृहस्पतियज्ञमिदं तन्मे मनः प्राणप्रतिष्ठितो वरदो भवः। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा आसनं नमः गोपीजनवल्लभाय स्वाहा पादासनं नमः गोपीजनवल्लभाय स्वाहा अर्घ्यं स्वाहा गोपीजनवल्लभाय स्वाहा गन्धोर्नमः। ॐ गोपीजनवल्लभाय स्वाहा पुष्पाणि भूषट। ॐ गोपीजनवल्लभाय स्वाहा रूपं स्वाहा। ॐ गोपीजनवल्लभाय स्वाहा दीपं स्वाहा द्रौपदीकान्तप्रत्यात्मन्यं स्वधाः। नैवेद्य संस्कारं लेन वीक्षणं प्रोक्षणं दारुणागुण्ठनं ग्रामदुग्धमहामुद्राय परिगृह्णामि। ॐ ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय समर्पयामि नैवेद्यार्थप्रत्यात्मन्यं स्वधा प्राणाय स्वापानाय व्यानाय सदनाय सतमानाय स्वामृतविधानमस्ति ग्रासमुद्रां दर्शयते मुखवासन्ति प्रत्याचमन्यं स्वधां प्रार्थनापूर्वकं नमस्करोमि। हरि ओं भूर्भुवः। ॐ त्रिगुरुभ्यो नमः परमगुरुभ्यो नमः परापरगुरुभ्यो नमः परमेष्ठिगुरुभ्यो नमः गणेशाय नमः दुर्गाय नमः सरस्वत्यै नमः भास्कराय नमः। ॐ। ग्रामदेवताय नमः स्थानदेवताय नमः कुलदेवताभ्यो नमः पितृमातृचरणेभ्यो लक्ष्मीनारायणभ्यो नमः सर्वेभ्यो देवेभ्यो नमो नमः। हरिः ओम्। ॐ भूरस्य विश्वधाय विश्वस्य भुवनस्य जवृतिमृतप्रतिमाहिष्ये तन्मे मनः आद्य नमो नमः। ॐ वर्णाय वर्णसदाय नमः रूपाय तेज प्रहिततेज अजिततेज धनुष्भ्यो नमो नमः। गन्धोद्वाराद्रादष्टानित्यपुष्टं ॐ भद्रगण्डकारि सर्वशत्रुभ्यः करीश्वरं सर्वभूतानां तमहापमहेत्र्यं वा। ॐ दुर्भाग्यदमुण्डपुष्पाणि शर्याय नमो नमः। ॐ श्रीगुरुभ्यो नमो नमः। एवं गणपत्यादिगणाध्यदेवताभ्यो नमो नमः। गणानां त्वा गणपतिं गवामहे गणं त्वा प्रभृतिं गवामहे निधिनं त्वा निधिपतिं गवामहे गौतमः गणपतिं नमः वायुमुद्राय उच्च वरुणाय नमः वरुणाय वायुमुद्राय उच्च। ॐ स्थानदेवताय नमः वायुमुद्राय उच्च। इन्द्रादिसदयोपालभ्यो नमः वायुमुद्राय उच्च। ॐ सूर्यादि नवग्रहेभ्यो नमः वायुमुद्राय उच्च। ग्रामदेवताय नमः वायुमुद्राय उच्च। गणपत्यादिगणाध्यदेवताभ्यो सपरिवारभ्यो नमो नमः वायुमुद्राय उच्च। यवत यदिष्टपरिष्टानुजागरणावाहनमुक्तापुष्पनिध्याननिरोधः हृदय नमः श्रेष्ठाय उदरपवदन नेत्रागमपुरास्त्राय ॐ ॐ मनोर्ज्योतिर्चतमार्दिश्य प्रसूतिजज्ञमिदं प्राणप्रतिष्ठावधो भव। ॐ गणपत्यादिगणाध्यदेवताभ्यो नमः आसनं नमः। गणपत्यादिगणाध्यदेवताभ्यो नमः पादसनं नमः। गणपत्यादिगणाध्यदेवताभ्यो नमः अर्घ्यं स्वाहा। गणपत्यादिगणाध्यदेवताभ्यो नमः गन्धोर्नमः। गणपत्यादिगणाध्यदेवताभ्यो नमः पुष्पाणि पोषटः। गणपत्यादिगणाध्यदेवताभ्यो नमः धूपं स्वाहा। गणपत्यादिगणाध्यदेवताभ्यो नमः धूपं स्वाहा। द्रौपदीकान्तप्रत्यात्मन्यमस्पदाः नैवेद्यसंस्कारमूलेन ॐ गणपत्यादीनं नमः वीक्षणं प्रोक्षणं तारणं धनं ग्राममुद्राय परिपूर्णानि ॐ वा हस्ते पुष्पादलं गृहीत्वा ॐ गणानां त्वा गणपतिं हवामहे प्रणं त्वा गणपतिं हवामहे निधिनं त्वा निधिपतिं हवामहे कौसोममहं गणपत्यादिगणाध्यदेवताभ्यो नमो नमः। येषुनानाविधं गौरव्यामिनविद्यातप्रत्यात्मनियतं प्राणाय स्वापनाय व्यानाय शोधनाय सुतमानाय स्वाहा। अमृतविधानमस्ति ग्रासमुद्राहं दर्शयते। प्रार्थनापूर्वकं नमस्करोमि पुष्पाञ्जलिं गृहीत्वा ॐ आयुर्देहि दशं देहि श्रियं देहि त्वमेव च पुत्रपौत्ररूपं च देहि मे गणनायक। यस्य लोकनिस्थितामेका सिन्धुसागरनिम्नका कुकुशसागरसप्तपदिपाश्च मेदिनी उदरशिल्पस्थानि प्रपूजये घटस्थां स्थिरो भवः। हरिः ओम्। गन्धं गृहीत्वा भूमौ त्रिकोण षट्कोण वृत्ता तदभ्यष्टदलं कुर्या मुकुटपिडिक्ष्यः पद्ममुद्रां प्रदर्शयेत्। ॐ श्रीगुरुभ्यो नमः परमगुरुभ्यो नमः परापरगुरुभ्यो नमः परमिष्टिगुरुभ्यो नमः दुर्गाय नमः सरस्वत्यै नमः भास्कराय नमः आधारशक्तये नमः अनन्ताय नमः परमाय नमः मूलप्रकृते नमः रङ्गरजधे नमः गङ्गमधे नमः अङ्गात्मने नमः अन्तरात्मने नमः विज्ञानात्मने नमः। ॐ विद्यातत्त्वाय नमः ब्रह्मतत्त्वाय नमः वायुतत्त्वाय नमः। ॐ अनिरुद्ध्याय नमः वीर्याय नमः अज्ञानाय नमः पीठमध्ये मण्डुकाय नमः इति पीठपूजां कुर्याः। ॐ भूर्भुवः स्वः। ॐ यन्त्रराजाय विद्महे वरप्रदाय धीमहि तन्नो यन्त्रं प्रचोदयात्। ॐ मनोर्ज्योतिर्षतमार्जस्य बृहस्पतिजज्ञमिदं प्राणप्रतिष्ठावृतो भवः। हरिः ओम्। ॐ गणानां त्वा गणपतिं हवामहे प्रणं त्वा प्रियपतिं हवामहे निधिनं त्वा निधिपतिं हवामहे वासो ममः। हरिः ओम्। ॐ एकदन्तं चतुरस्तं पाशङ्कुशधारणम् एकं नित्यं विमलवदलं सद्वमासं विद्महे। ॐ नमः गणपत्यै नमो नमः। हरिः ओम्। ॐ गणानां त्वा एतस्य मन्त्रस्य ब्रह्मारोधिः गायत्री छन्दः श्रीगणपति महादेवता तवार्चनि विनियोगो। ॐ गणानां त्वाङ्गुष्ठाभ्यं नमः गणपतिं तर्जनीभ्यं स्वाहा। हवामहे प्रणं त्वा मध्यमाभ्यं अनामिकाभ्यं कनिष्ठाभ्यं गोषटाशिखाय गोषटनेत्राभ्यं गोषटस्त्राय पुट ध्यानम्। ॐ करवं स्थूलधनो गजेन्द्रवदनं सुन्दरं नानारत्नसुभाषितं दिमयनं गणपति तं नमामि। ॐ गं गणपतये नमः। ध्यानपुष्पं समर्पयामि। ॐ मनोर्ज्योतिर्षतमार्जस्य बृहस्पतिजज्ञमिदं मा कायदं कर्मदं मा श्रवणनं मानसं वा प्राधं वीतमपीतं वा सर्वमेव समानयाः प्राणप्रतिष्ठितो वरदो भवः। ॐ। हरिः ओम येषु चक्षुः ग्रहणे विनियोगः। ओं गणपतये नमः। गणपतिं वयं गणपत्रात्राय गच्छता या गच्छता या तिष्ठा प्रतिष्ठानं प्रजाग्रहण आवाहं संस्थापन निध्यान निरोधन हृदय नमः शिरसे स्वाहा शिखाय मुद्रकवच नेत्राकं मुद्रास्त्राय पुरां धन धनमुद्रामृतमुद्राय परिङ्गृणानि। ओम ओम भूर्भुवः स्वः गणपतये नमो नमः। ओम प्रजापतये नमः। अनिरुद्धाय नमः। अपीर्ज्याय नमः। ज्ञानाय नमः। गणपतये नमः। शूलदन्तपासंकुशभैवतधेर्विमुद्रां दर्शयते। ओम गणपतये नमः। ओम गणपतये आसनं नमः। गणपतये पादनं नमः। गणपतये अर्घ्यं स्वाहा। गणपतये गन्धोर नमः। ओम गणपतये पुष्पाणि भूषट। ओम गणपतये नमः। एषोः धूपं स्वाहा धूपन्ते आचमन्यमुश्वदाः। ओम गणपतये नमः। एषु दीपं स्वाहा दीपान्ते प्रति आचमन्यमुश्वदाः। दीपान्ते प्रति आचमन्यमुश्वदाः। नमस्करोमि। गोपत्र काटतो। नैवेद्य संस्कारमयेन वीक्षान्तधनमुद्रामृत्य परिङ्गृणानि। ओम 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 धर्माय नमः। ओम ज्ञानाय नमः। ओम वैद्याय नमः। ओम ऐश्वर्याय नमः। ओम ब्रह्मणाय नमः। ओम महालक्ष्मी नमो नमः। ओम गणानां त्वा गणपतिं हवामहे प्रियं त्वा प्रियं हवामहे गणपतिं हवामहे गौतमो नमः। ओम गणपतये नमः। हेतुनानाविधं समर्पयामि नैवेद्यं सदाः। ओम प्राणाय स्वाहा। अपानाय स्वाहा। व्यानाय स्वाहा। सतमानाय स्वाहा। अमृतविदानमस्ति ग्रासमुद्रां दर्शयते। मुखवादन्ते प्रति आत्मन्यं स्वदाः। प्रार्थनापूर्वकं नमस्करोमि। हरि ओम गं गणपतये नमो नमः। हरि ओम ओम गं गणपतये नमः। सुस्थिरो भवः। जागृत पूजा करिष्यामि तावतं सुस्थिरो भवः। ऋषिः अग्निवैश्वानरदेवताः वैष्णवाग्निकुण्डे मावयमुत्राय गच्छत। ओम वैष्णवाग्ने नमः। वैष्णवाग्निमावयं वैष्णवाग्नित्राय गच्छ। य वत्स यतिष्ठादरिष्ठानपूजाग्रहण आवाहन संस्थापन्न सनिध्यान सनिरोधन हृदय नमः शिरे स्वाहा शिखाय वज्रकवचे नेत्राय गन्धोदर वस्त्राय पटावं धनमुद्राय परिङ्गृणानि। ओम ओम भूर्भुवः स्वः वैष्णवाग्ने नमः। वैष्णवाग्ने नमः। आर्य आसनो नमः। वैष्णवाग्ने नमः। आर्य पादासनो नमः। वैष्णवाग्ने नमः। आर्य अर्घ्यं स्वाहा। वैष्णवाग्ने नमः। आर्य पुष्पाणि भूषटः। वैष्णवाग्ने नमः। ईशधूपं स्वाहा। वैष्णवाग्ने नमः। ईशदीपं स्वाहा। वैष्णवाग्ने नमः। धूपदीपान्ते प्रति आचमन्यं स्वधाः। ओम वैष्णवाग्ने नमः। एषोः नैवेद्यं स्वाहा। नैवेद्यात् प्रति आचमन्यं सदां प्राणाय स्वाहा। ओम प्राणाय। ओम अपानाय स्वाहा। ओम अपानाय। ओम व्यानाय स्वाहा। ओम व्यानाय। ओम उदानाय स्वाहा। ओम उदानाय। ओम समानाय स्वाहा। ओम समानाय। ओम विष्णु पुण्याहं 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 एवमस्तु विज्ञापयामुच्यतं गो ब्राह्मणेभ्यः शुभं भवतु राज्ञं प्रदानं येषु गणपति आदि हवन परमाणे शुभाय शुभं भवतु शुभं भवतु शुभानि भवतु। ओम प्रजापतये स्वाहा इदं प्रजापतये पूर्वागार। ओम इंद्राय स्वाहा इदं इंद्राय उत्तरागार। ओम जमाय स्वाहा इदं सोमाय। ओम भूर्भुवः गणपति आदि पुरस्कृत्यादि नमस्कृत्याय स्वाहा इदं स्तुत्याय। ओम ऋग्वेदाय नमः। ओम श्यामवेदाय नमः। ओम अथर्ववेदाय नमः। ओम स्वाहितस्य मन्त्रस्य प्रजापतिशिष्णि छन्दः सूर्यदेवता महाव्यावृत्ति विनियोग ओम भूर्भुवः स्वः स्वाहा इदमग्नये। ओम ऋग्वेदाय नमः यजुर्वेदाय नमः श्यामवेदाय नमः अथर्ववेदाय नमः। ओम भुवैतस्य मन्त्रस्य प्रजापतिशिष्णि छन्दः सूर्यदेवता वर्जने विनियोग ओम भूर्भुवः स्वः स्वाहा एवं सूर्याय। ओम ऋग्वेदाय नमः। ओम श्यामवेदाय नमः। ओम अथर्ववेदाय नमः। ओम स्वाहितस्य मन्त्रस्य प्रजापतिशिष्णि छन्दः निवास सूर्योदेवता वर्जने विनियोग महाव्यावृत्ति ओम भूर्भुवः स्वः स्वाहा इदम् अग्निवायुसूर्येभ्यः। ओम गणनन्द्वा गणपतिं हवामहे प्रणन्दावृपतिं हवामहे निधिनन्द्वा निधिपतिं हवामहे वासो ममः स्वाहा इदं महागणपतये। ओम गणनन्द्वा गणपतिं हवामहे प्रणन्दावृपतिं हवामहे निधिनन्द्वा निधिपतिं हवामहे वासो ममः स्वाहा इदं महागणपतये। ओम गणानन्द्वा गणपतिं हवामहे प्रियनन्द्वा प्रियपतिं हवामहे निधिनन्द्वा निधिपतिं हवामहे वाभ्यं स्वाहा लक्ष्मीनृसिंहाभ्यं। ओम नमो क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा नमो राधाकृष्णाभ्याम्। ओम नमः शिवाय स्वाहा इदं गोपेश्वराय। ओम नमः शिवाय स्वाहा इदं गोपेश्वर महारुद्राय। ओम नमः शिवाय स्वाहा इदं गोपेश्वर महारुद्राय। ओम ह्रीं गोवत्रिकाय नमो नमः। ओम उत्तिष्ठापुरुषिकं दुर्गे भगवती समे स्वाहा इदं भगवती देव्यै। ओम उत्तिष्ठापुरुषिकं दुर्गे भगवती समे स्वाहा इदं भगवती देव्यै। ओम उत्तिष्ठापुरुषिकं दुर्गे भगवती समे स्वाहा इदं भगवती देव्यै। ओम गणपतये स्वाहा इदं गणपतये। ओम कार्तिकेयाय स्वाहा इदं कार्तिकेयाय। ओम ह्रीं पार्वती देव्यै स्वाहा इदं पार्वती देव्यै। ओम नन्दीश्वराय स्वाहा इदं नन्दीश्वराय। ओम भृङ्गरीटये स्वाहा इदं भृङ्गरीटये। ओम कीर्तिमुखाय स्वाहा इदं कीर्तिमुखाय। ओम नागभूषणाय स्वाहा इदं नागभूषणाय। ओम नमः शिवाय स्वाहा इदं लिङ्गराजाय। ओम नमः शिवाय स्वाहा इदं लोकनाथाय। ओम नमः शिवाय स्वाहा इदं पूर्णेश्वराय। ओम भूर्भुवः स्वः। ओम नमो नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुं प्रचोदयात्। ओम यद् विष्णुं परं पदं सदा पश्यन्ति सुरैर्विजयचक्षुराजन्य स्वाहा। ओम नमो नारायणाय। ତୁ ଘରକୁ ଯିବୁ କି କଣ? ଯାଇନି ଘରକୁ, ଏଇଠି ବଇଛୁ ଟି? ପ୍ରଚୋଦୟାत् स्वाहा। ଓମ୍ ଯଦି ଯିବ ଆମ ଭାଇକି ନାରାୟଣାୟ। ଡାକିଦେ। ଘଣ୍ଟ ବାଡ଼େଇଲେନି କି ଆସିଥାନ୍ତେ ସବୁ। ବାଡ଼ା ଦଉନୁ ଘଣ୍ଟଟା ସେପଟେ ଅଛି। ଦିଅ। रुद्राय परिपूर्णानि। ओम ओम गणपते नमः। गणानन्द गणपति हवामहे प्रणन्द प्रियपति हवामहे नित्यनन्दानि देवति हवामहे वासो ममः एष आत्मिकं समर्पयामि। हरि ओम। हरि ओम। इदग्मुहावे प्रदननमयस्तु सविरगुं सर्वं गणमुसस्तय आत्मधन्य प्रदाधन्य पशुधन्य लोकधन्य वैधन्य समार्तुः तथा। ओम अग्नि देवता वातो देवता वसवो देवता सूर्या देवता चन्द्रमा देवता दिशा देवता मरुतो देवता विश्वे देवा देवता पुण्यो देवतम्। ओम कर्पूरगौरं करुणावतारं संसारधारं भुजगेन्द्रहारं। भवानी सहितं नमामि। हरे मुरारे मधुबैदवारे गोविन्द गोपाल मुकुन्द सौरे यज्ञेषु नारायण कृष्ण विष्णु निराश्रय मां जगदीश।